गोक्षेमार्थं ग्रामक्षेमार्थं भारतदेशः अभिवृद्धिप्राप्तवाप्यार्थसिद्ध्यर्थं शुक्रवारे श्रीसुक्ताचरणमुदविषेन्माहो हरिः ओम् हिरण्यवर्णामरिणीं स्वर्णप्रदां चन्द्रामृण्महीं लक्ष्मीं छादवेदो मापः कामछादवेदो लक्ष्मीमणब्राह्मणीः यस्यामृण्यं देयं नाम शम्भुरुषाणहं अश्वपूर्वां बलवत्याः स्थिनादप्रमोदिनीं श्रियं देवे वक्मये श्रीमादेवी च तताः कांसोऽस्मिन्निरण्यप्राहाराम् अत्रां गणन्तीं कृष्णां तर्पयन्तीं भक्मेस्तां पद्मनां बभ्ये श्रियं चन्द्रां प्रभातां रक्षसां गणन्तीं श्रियं रोदहारां तां लक्ष्मीं शतमहं प्रवर्ते लक्ष्मी नश्यतां त्वां नेहे आदित्यवने सोदल्वा दशलां दशां मायान्दराख्या भाग्या अलक्ष्मीः वैगमां देशकीर्तिर्मन्ना सह प्रादुर्राष्ट्रकीर्तिं ददातु मे शुद्धबाधामलां ज्येष्ठां लक्ष्मीनाशां भूतं च सर्वं निर्घातं तद्बाधां दुर्वादशां प्रत्यक्षां लक्ष्मी ईश्वरीं सर्वविदानां पाण्डवत्वये श्रियं मनसः कामादिमासः सत्यमहिमहि कृष्णां रुपुण्यशश्वेदां सह कर्तमेन प्रजा ददामहि सम्भकर्तमा श्रियं आशमे गुले मातं पद्मानीम् आवाश्वे वशमे दिवे ऋषदेवी मातं श्रियं आशमे गुले मात्रां स्कन्निं श्रुतिं धनां पद्मालीं चन्द्रां गन्महीं लक्ष्मीं छादवेदमाप धात्रां स्कन्निमिष्टिं स्वर्णां मालीं सूर्यां गन्महीं लक्ष्मीं छादवेदमाप तामछादवेदो लक्ष्मीं मनग्राम्णीं यस्यां प्रभुगं ध्येयं स्वस्वां ध्येयं पुरुषाणहं पद्मप्रिये वत्सनि पद्मस्ते पद्मालिदाक्षे विश्वप्रिये विष्णुमनोनुकूले तत्पादमधीसन्निधत्वाः श्रेयजालस्याने दातु श्रीमजानां सत्यसभि श्रेयदस्यं ददाय सन्ततं सावत्तं सन्दत्तं एवं वेदाः सविष्कोङ्गो ओं महादेव्यै च विद्महे विष्णुभक्त्यै च धीमहि तन्नो लक्ष्मीं प्रचोदयात् ओं महादेव्यै च विद्महे विष्णुभक्त्यै च धीमहि तन्नो लक्ष्मीं प्रचोदयात् त्रिलोक्धराय विद्महे सरस्वत्यै च धीमहि तन्नोदरा प्रचोदयात् देवी महालक्ष्मी सर्वसौभाग्यमेधी तावयाय नमः कावेरी च